नमामः सदा केशवं योगिवर्यं नमामो वसिष्ठं पथं दर्शयन्तं प्रभो तेन किञ्चित् स्वलाभार्थकाङ्क्षा न तृष्णाय सोगीतिकायाः प्रजासु सदा हिन्दुसङ्घस्य प्रोज्जीवनार्थं चरन्तं प्रशस्तं पथं दर्शयन्तं न दृष्टा ददन्तर्ज्वलन्ताग्निकीला स्फुरन्मन्दहासेन या संवृता सा महामोहतामिश्रमग्नार्स्वं बन्धुर्समुद्धारणार्थं हुतं जीवितं यत् विना सङ्घशक्त्या न हिन्दोः प्रतिष्ठा न कीर्तिर्न सौख्यं न शान्तिर्न स्वेच्छा इदं बोधयर्दर्शयर्सङ्घमन्त्रम् अमोघं त्वया स्थापितं सङ्घतन्त्रं स्वदेशस्य धर्मस्य लोकस्य व्याधेः निदानं सुनिश्चित्य सङ्घौषधेन प्रदत्तं पुनर्जीवनं दीप्तिमन्तं त्वया हयभीषग्वर्व तुभ्यं नमोऽस्तु।